ओम श्री गणेशाय नमः। श्री सूर्याय नमः। श्री सूर्यरक्षाय स्तोत्रम्। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मय स्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम्। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्छविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराज गुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्री सूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम्। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्छविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराज गुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्।
श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहं। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्छविद्युतं ध्यानप्रशान्तिहिम्यास्त्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराज गुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्छविद्युतं ध्यानप्रशान्तिहिम्यास्त्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराज गुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु।
सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं। श्रीरामपूजितं भानुं तमोराक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहं। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं। श्रीरामपूजितं भानुं तमोराक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहं। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोक
सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम्। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं
भानिधिं प्रणमाम्यहम् श्रीरामपूजितं भानुं तमो राक्षसहारिकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम् जीवितं जीवसंरक्षं जीवशक्तिप्रदीपिकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम् सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम् श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीरामपूजितं भानुं तमो राक्षसहारिकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम् जीवितं जीवसंरक्षं जीवशक्तिप्रदीपिकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम् सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम् श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्
श्रीरामपूजितं भानुं तमो राक्षसहारिकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिरासुरदृढीकारं भानिधिं प्रणमाम्यहं। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्याधिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाठिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारिकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिरासुरदृढीकारं भानिधिं प्रणमाम्यहम्। जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्याधिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाठिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं
तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम् पाठिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहं सप्तास्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहं मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम् श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम् पाठिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहं सप्तास्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहं मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम् श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं श्रीरामपूजितं भानुं तमो राक्षसहारकं
शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरड्डीकारं भानिधिं प्रणमाम्यहं। जीविदं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्छविद्युतं ध्यानप्रशान्तिहिम्यास्त्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारिकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरड्डीकारं भानिधिं प्रणमाम्यहम्। जीविदं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्छविद्युतं ध्यानप्रशान्तिहिम्यास्त्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारिकं
शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं। जीविदं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाठिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्छविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराज गुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारिकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम्। जीविदं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाठिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्छविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराज गुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारिकं
शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहं पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहं सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्यास्त्रं भानिधिं प्रणमाम्यहं मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम् श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहं जीवितं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहं पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहं सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्यास्त्रं भानिधिं प्रणमाम्यहं मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम् श्रीसूर्यार्पणमस्तु। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं श्रीरामपूजितं भानुं तमो राक्षसहारकं
शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीप्यप्रकाशं च अन्तश्चक्षुर्विकासकं शिरासरद्रढीकारं भानिधिं प्रणमाम्यहं। जीविदं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशनं दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्ताश्वरथयानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिमसंहतिविद्रावं गङ्गाप्रवाहभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानच्चविद्युतं ध्यानप्रशान्तिहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलायन भाकोश मह्यं देहि सुमङ्गलं। त्यागराजगुरुस्वामी शिष्यापुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। श्रीसूर्यार्पणमस्तु।